ॐ नमः शिवाय नमस्कार आपण आहात शिव मङ्गलाष्ट भवाय चंद्रचूडाय निर्गुणाय गुणात्मने कालकालाय रुद्राय नीलग्रीवाय मङ्गलं वृषारूढाय भीमाय व्याघ्रचर्माम्बराय च पशूनां पतये तुभ्यं गौरीकान्ताय मङ्गलं भस्मद्दुलितदेहाय व्यालयज्ञोपवीतिने रुद्राक्षमालभूषाय व्योमकेशाय मङ्गलं सूर्यचन्द्राग्निनेत्राय नमः कैलासवासिने सच्चिदानन्दरूपाय प्रमथेशाय मङ्गलम् मृत्युञ्जयाय साम्बाय स्तुष्टिस्थित्यन्तकारिणे त्र्यम्बकाय सुशान्ताय त्रिलोकेशाय मङ्गलं गङ्गाधराय सोमाय नमो हरिहरात्मने उग्राय त्रिपुरघ्नाय वामदेवाय मङ्गलं जाताय शर्वाय दिव्यज्ञानप्रदायिने ईशानाय नमस्तुभ्यं पञ्चवक्त्राय मङ्गलं सदाशिवस्वरूपाय नमस्तत्पुरुषाय च अघोराय च घोराय महादेवाय मङ्गलं मङ्गलाष्टकमेतद्वै शम्भोर्यः कीर्तयति ने तस्य मृत्योभयन्नस्ति रोगपीडाभयं तथा